नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतोत ईशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या नयिषु शिवतमा शिवम् बभूव ते धनुः शिवा शरद्याय तमतया नो रुद्रमृडय या ते रुद्रशिवा धनूरघोरा पापकाशिनी तया नस्तरुपाशन्तमया गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते विपर्ष्यस्तवे शिवार्गिरित्रताम् कुरु माहि गुंसे पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमना असत् अध्यवोचदति भक्ता प्रथमो दैव्योऽभिषक् अहेगश्च सर्वान् चम्बयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणबुधवभ्रः सुमङ्गलः ये क्षेमागुम् रुद्रा अभितो दिक्षु श्रुताः सहस्रशो वैशागुम्भेणयीमहे असव्यो वसत्पतिनीरग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वा भूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राख्याय मीलुषे अतो ये तस्य सत्त्वानोऽहम् तेभ्यो करन्नमः प्रमुञ्च धन्वणस्त्वमुभयोराग्नियोज्याम् याश्च ते हस्तयिषवः पराता भगवो भव अवदत्य धनुस्त्वगुम् सहस्राक्षरते शुधे निषेयशल्यानाम् मुखाशिवो नः सुमना भव नित्यम् धनुः कपर्तिनो विशल्यो बाणवागुम्बुता हणे सन्नस्येषव आपुरस्य निषङ्गतिः या ते हेतिर्मेरुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नारदाय कृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अदो ययिषुतिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय पिशीमते पतीनाम् पतये नमो नमो बभ्रुषाय विद्यादिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्य हेत्यै जगताम् पतये नमो नमो रुद्राय तथा क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय स्तपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नमो उच्चैर्घोषाय कर्णयते पत्तीनाम् पतये नमो नमः कृष्णवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आध्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमो निषङ्गिण इषुतिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्थायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः श्रिकाविभ्यो जिगागुम् सत्यो पुष्णताम् पतये नमो नमो शिवभ्यो नक्तञ्जरद्य प्रकृन्तानाम् पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नम इषुमभ्यो धन्वादिभ्यश्च वो नमो नमः धन्वाणेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो
विश्वपतिभ्यश्च वो नमः नमाद्यादिनेभ्यो विविद्यन्तेभ्यश्च वो नमो नममुगणाद्यस्तृगुंहतेभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथेभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो सेनाभ्यस्तेनादिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो यजुकृभ्यो तन्मकृभ्यश्च वो नमो मृगयुभ्यश्वरिभ्यश्च वो नमो श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्तिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्ठाय च नमो भीरुत्तमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिदाय च नमः शीघ्र्याय च शीघ्राय च नमः ऊर्ण्याय च वस्मन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिशल्याय च नमो यान्याय च क्षेम्याय च नमो बुद्ध्याय च खल्याय च नमः श्रोत्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावपिन्दते च नमो कर्मिणे च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्वरसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषु विमते च नमस्तीक्ष्णेषवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वश्याय च मश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुकाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च गौर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः कार्याय च लाभ्याय च नमः शस्याय च वेन्याय च नमः सिहत्याय च प्रभात्याय च नम इरिण्याय च प्रमत्याय च नमः किगुंशिलाय च क्षयणाय च नमः प्रमर्दिने च पुनस्तये च नमो गोष्ट्याय च कृत्याय च नमः कल्व्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च नमस्याय च नमः शुष्क्याय च हरित्याय च नमो लोभ्याय चोलभ्याय च नमः पूर्व्याय च शून्याय च नमः वन्याय च वर्णशद्याय च नमो पुरमाणाय च विद्यते च नमः क्षिदते च प्रक्षिदते च नमो वक्किरिकेभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वक्केभ्यो नम आनिर्हतेभ्यो नम आमीभक्केभ्यः द्रावे अन्धसस्पते दरिद्रं नीललोहित येषां पुरुषामेव
येषाम् पशूनाम् माभेर्मानो मूलेषाम् किञ्चनामवत् या ते रुद्रशिवा नमो शिवा विश्वाहवेशजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुम् रुद्राय तमसेकपत्तिने क्षयद्वीराय प्रभरामहे मतिम् यथा निःश्रमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्राणे अस्मिन्ननातुरम् मृडानो रुद्रोतनो वयस्कृति क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय चे पिता तदस्यामतवरुद्रप्रणीतो मानो महान्तमुतमानो अर्धकम् मानमुक्षन्तमुतमानमुक्षितम् मानो वदे पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिणः मानस्तोकेतन ये मानहायुषि मानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितोपदेहायुष्मन्तो नमसा विधेमते आरात्ते गोघ्नमुतपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते वस्तु रक्षा च नो अधिजदेव भोग्यरा च न शमयच्छद्विबर्हाः सुनिश्रुतम् रक्तसदम् युवानम् मृगन्न हेमोपहत्वमुग्रम् मृडाजरिद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तुपरित्वेषस्य दुर्मतिरघायोः अवस्थिरामकवद्यस्तनुष्वमेध्वस्तोकायतनयाय मृडय मीनुष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधम् विधाय कृत्तिम् वसाण आचरपिनाकम् विप्रदागहि प्रियेरविलोकित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवत्पराचीनामुखाकृते सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् येषागुम् सहस्रयोजने मधन्वानि जन्मसे अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाहति नीलग्रीवा श्रीकण्ठाः शर्वाहतः क्षमाचराः नीलग्रीवा श्रीकण्ठानि वगुम् रुद्रार्वश्रुताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विजितासक्तपन्तिनः ये अन्येषु विविद्यन्ति पात्रेषु विपतो जनान् ये पदाम्बविरक्षयाैरभृतायभ्युतः ये तीर्थानि प्रचरन्ति शिखावन्तो निजङ्गिनः य एतावन्तश्च भूयागुंशश्च दिशो रुद्रावितस्थिरे येषागुम् सहस्रयोजने मधन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिदमस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दश जोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयम् विष्णो यश्च नो द्वेष्टितम् भोजम् मे दधामि ॐ शान्तिः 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 त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सु यमोषधीषु यो रुद्रो विश्वामुपराणि वेश तस्मै रुद्राय नमोऽस्तु ये ते सहस्रमयुतम् पाशा मृत्यो मत्याय हन्तवे तान् विज्ञस्य मायया सद्भानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो माविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टिवियस्विषुः सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशो मनसाय रुद्रम् नमोभिद्धेवमसुरम् तवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजो यगुम् शिवाविमर्शनः ॐ शान्तिः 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 ॐ अग्ना विष्णु सचोषसे मा वर्धन्तु माङ्गिरः
वाजेभिरागतम् वाचश्च मे प्रसवश्च मे प्रगतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तम् च आधीतम् च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनूश्च मे धर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्यैष्ठ्यम् च आधिपत्यम् च मे मन्युश्च मे भावश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्राघुजा च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुगम् च मे सुपथम् च मरुद्धम् च मरुद्धिश्च मे कृत्तम् च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे छन्द मे मयश्च मे प्रियम् च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सोश्च मे प्रसोश्च मे धीरम् च मे लगश्च मरुतम् च मे मृतम् च मे जक्ष्मम् च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वम् च मे नमित्रम् च मे भयम् च मे सुगम् च मे शगनम् च मे सूषा च मे सुदिनम् च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतम् च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रम् च औद्धित्यम् च मे रगिश्च मे राजश्च मे पुष्टम् च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भोजश्च मे पूर्णम् च मे पूर्णतरम् च मे क्षितिश्च मे कूजवाश्च मे नम् च मे क्षुच्च मे व्रीहयश्च मे गवाश्च मे वाशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरगश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यम् च मे गश्च मे सीसम् च मे त्रपुश्च मे श्यामम् च मे लोहम् च मे अग्निश्च आपश्च मे वीरुधश्च ओषधयश्च मे कृष्णपत्यम् च मे कृष्णपत्यम् च मे ग्राम्याश्च मे पशव रण्याश्च यज्ञेन कल्पन्ताम् वित्तम् च मे वित्तिश्च मे भूतम् च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च
मेऽश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षम् च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मेदाभ्यश्च मेऽधिपतिश्च म उपागुंशुश्च मेऽन्तर्यामश्च म ऐन्द्रवाजवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रगणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीजाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णिगाश्च मे तृचश्च मे चमसाश्च मे ग्रावाणश्च मे परवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वाजव्यानि च मे पूतभृच्च म आधवनीयश्च म आग्नेध्रम् च मे हविर्धानम् च मे गृहाश्च मे ततश्च मे पुरोडाशाश्च मे पचताश्च मे बभृथश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे चक्वरीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृक्ष मे साम च मे स्तोमश्च मे गजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रतम् च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्र्यविश्च मे त्र्यवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्ठवाच्च मे पष्ठौही च म उक्षा च मे वशा च म ऋषभश्च मे वेहश्च मे नग्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेऽष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मेऽष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्निगश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च इडादेव होर्मनुर्यज्ञनीर्बृहस्पतिरुत्थामदानि शगुंषिषद्विश्वे देवाः सूक्तवाचः पृथिवीमातम् मामाहि
मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः शान्तिः शान्तिः।